श्रीगणेशाय नमः श्रीमद्दत्तात्रेय गुरुवे नमः अथ ध्यानम् दिगम्बरभस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदा च पद्मासनस्थं रविसोमनेत्रं दत्तात्रेय ध्यानं भीष्टसिद्धिदम् काषाय वस्त्रकरदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये कृते जनार्दनो देवस्त्रेतायाम् रघुनन्दनः द्वापारो रामकृष्णौ च कलौ श्रीपादवल्लभः ॐ नमो विघ्नहरा गजानना गिरिजा कुमारा जय जयाजी लम्बोदरा एकदन्ता शूर्पकर्णा त्रैमूर्तिराजा कृष्णा तिरी वास करूनी ओजा सद्भक्त तेथे करति अनन्दा त्यादेव स्वर्गी बहति विनोदा जय जयाजी सिद्धमुनि तू तारक भवार्ण वातुनी संदेह होता माझे मनी आजी तुवा कुडे केले। ऐशी शिष्याची विनंती ऐकुनी सिद्ध काय बोलती साधु साधु तुझी भक्ती प्रीती पावो श्री गुरु चरणी। भक्तजनरक्षणार्थ